मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैष्यसि युक्त्वैवम् आत्मानं मत्परायणः। इति श्रीमद्भगवद्गीतायां श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। मत् मनाः भव मत् भक्तः मत् याजी मां नमस्कुरु मां एव एष्यसि युक्त्वा एवम् आत्मानं मत् परायणः। मन्मना भव मद्भक्तो मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मद्याजी मां नमस्कुरु। मामे वैष्यसि युक्त्वैवम् मामे वैष्यसि युक्त्वैवम् आत्मानं मत्परायणः आत्मानं मत्परायणः। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैष्यसि युक्त्वैवमात्मानं मत्परायणः मामे वैष्यसि युक्त्वैवम् आत्मानं मत्परायणः। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैष्यसि युक्त्वैवमात्मानं मत्परायणः। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैष्यसि युक्त्वैवमात्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।